प्रधानमंत्री नरेंद्र मोदी अद्य फ्रांस संयुक्तारबामीरातयोः यात्राम् उद्दिश्य प्रस्थितः। बैस्टिल डे परेड इत्यत्र सैनिकपदसञ्चलने उपस्थित्या सममेव फ्रांस राष्ट्रपतिना मैक्रो इत्यनेन सह समाचरिष्यति द्विपक्षीयवार्ताः। सीनेट नेशनल असेंबली इत्यस्य अध्यक्षैः समम् अपि करिष्यति सम्मेलनम्। संयुक्त अरबामीरात यात्रावधौ प्रधानमंत्री मोदी संयुक्त अरबामीरातस्य राष्ट्रपतिना अबुधाबी इत्यस्य शासकेन शेख मोहम्मद बिन जायद अल नाहयान इत्यनेन समं करिष्यति संवादम्। ऊर्जा, शिक्षा, खाद्य, सुरक्षा, संस्कृति सन्निभाः विषयाः सविस्तरं चर्चिष्यन्ते। इंडोनेशिया यात्रायां गतः अस्ति विदेशमंत्री डॉक्टर एस जयशंकरः। अद्य जकार्ता नगरे आयोक्ष्यमाणे आसियान भारत पूर्वेशिया शिखर सम्मेलने अथ आसियान क्षेत्रीय मंचे विदेशमन्त्रिणां सम्मेलने भविष्यति सम्मिलितः। गतदिने इंडोनेशिया, मलेशिया, ऑस्ट्रेलिया, वियतनाम सहितानाम् अनेकेषां देशानां स्वीय समकक्षैः समं सम्मेलनं समाचरितवान्। जकार्ता नगरे भारतीय समुदायः अपि तेन संबोधितः। NFT इति नॉन फंजिबल टोकन आर्टिफिशियल इंटेलिजेंस मेटावर्स इत्येतस्य युगे अपराध सुरक्षा संदर्भम् अवलंब्य G20 समूह सम्मेलनम् अद्य प्रभृति हरियाणायाः गुरुग्रामे समारभते। सम्मेलनस्य उद्घाटनसत्रं संबोधयिष्यति केन्द्रीय गृह सहकारिता मंत्री अमित शाह। ऋतुविज्ञान विभागेन पश्चिम बंगाल सिक्किमयोः कृते अद्य रक्तसञ्चेतना प्रकाशिता। दिल्ल्यां नारंगवर्णीया सञ्चेतना प्रकाशिता। यमुना नद्याः जलस्तरं संकटचिह्नम् अतिक्रम्य प्रवहति। दिल्ल्याः उपराज्यपालः दिल्ली आपदा प्रबंधन प्राधिकरणस्य उपवेशनम् आकारितवान्। अपि च क्रीडावार्तासु भारत वेस्ट इंडीज दलयोः मध्ये प्रवर्तमाना अस्ति क्रिकेट निकषस्पर्धा। अद्य स्पर्धायाः द्वितीयं दिनम् अस्ति। वेस्ट इंडीज दलेन प्रथमपाल्यां सार्धैकशत धावनाङ्काः अर्जिताः। भारतेन च तावत् 80 धावनाङ्केषु क्रीडति। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य फ्रांस संयुक्त अरब अमीरातयोः यात्राम् उद्दिश्य प्रस्थितः। तत्र सः न हि केवलं द्विपक्षीय प्रकरणेषु सविस्तरं चर्चां करिष्यति, प्रत्युत अन्ताराष्ट्रीय प्रकरणेषु अपि विचारं समाचरिष्यति। फ्रांस देशस्य राष्ट्रपतेः इमैनुअल मैक्रोन् इत्यस्य निमन्त्रणं स्वीकृत्य प्रधानमंत्री नरेंद्र मोदी पेरिस नगरम् अपि गमिष्यति। अथ सीनेट नेशनल असेंबली इत्यस्य अध्यक्षैः समम् अपि सम्मेलनं करिष्यति। प्रधानमंत्री बैस्टिल डे परेड इत्यत्र सैनिकपदसञ्चलने अतिथित्वं निभालयिष्यति। अत्र सैनिकपदसञ्चलने सेनात्रयस्य भारतीय सशस्त्रबलानाम् एकः समूहः अपि सहभागितां करिष्यति। फ्रांस यात्रायाः अनन्तरं प्रधानमंत्री नरेंद्र मोदी जुलाई मासस्य 15 दिनाङ्के अबुधाबी यात्रायै गमिष्यति। प्रधानमंत्री संयुक्त अरब अमीरातस्य राष्ट्रपतिना शेख मोहम्मद बिन जायद अल नाहयान इत्येतेन सह वार्तां करिष्यति। ध्येयमिदं यत् भारत संयुक्तारबामीरातयोः मध्ये व्यापकरणनीति सहभागिता अनुदिनं वर्धते। अथ प्रधानमन्त्रिणः एषा यात्रा ऊर्जा, शिक्षा, स्वास्थ्य, खाद्य, सुरक्षा, संस्कृति प्रभृति क्षेत्रेषु अनेकान् अवसरान् प्रदास्यति। एषा यात्रा वैश्विक प्रकरणेषु सहयोगं स्थापयितुं चर्चायाः अवसरम् अपि प्रदास्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य प्रभृति जुलाई मासस्य 15 दिनाङ्कं यावत् मध्यप्रदेश राजस्थान यात्रायां गमिष्यति। राष्ट्रपतिः अद्य मध्यप्रदेशस्य ग्वालियर नगरे अटल बिहारी वाजपेयी भारतीय सूचना प्रौद्योगिकी प्रबंधन संस्थानस्य चतुर्थे दीक्षांत समारोहे सहभागितां करिष्यति। राष्ट्रपतिः जयपुरे राजस्थान विधानसभायाः सदस्यान् संबोधयिष्यति। सायं तावत् जयपुरे राष्ट्रपतिः राष्ट्रमंडल संसदीय संघस्य तत्वावधाने राजस्थान विधानसभाद्वारा आयोक्ष्यमाणम् एकं सम्मेलनम् अपि संबोधयिष्यति।
NFT इति नॉन फंजिबल टोकन आर्टिफिशियल इंटेलिजेंस मेटावर्स इत्येतस्य युगे अपराध सुरक्षा संदर्भम् अवलंब्य G20 समूह सम्मेलनम् अद्य प्रभृति हरियाणायाः गुरुग्रामे समारभते। सम्मेलनस्य उद्घाटनसत्रं केन्द्रीय गृह सहकारिता मन्त्री अमित शाह संबोधयिष्यति। सम्मेलनस्य समापनसत्रं च इलेक्ट्रॉनिक सूचना प्रौद्योगिकी मन्त्री अश्विनी वैष्णवः संबोधयिष्यति। अमित शाह देशस्य 7 प्रमुख शैक्षणिक संस्थानेभ्यः साइबर स्वयंसेवी दलानि हरितध्वज प्रदर्शन पुरस्सरं प्रेषयिष्यति। विशेषरूपेण अभिज्ञाताः इमे स्वयंसेवकाः समाजे साइबर इति संगणकीय सुरक्षां प्रति जागरूकतायाः उत्पादनदिशि हानिकारक सामग्रीणाम् अभिज्ञानदिशि च कार्यं करिष्यन्ति। सममेव स्वयंसेवकाः इमे समाजं साइबर दृष्ट्या सुरक्षितं निर्मातुं प्रविधि सहायताम् अपि प्रदास्यन्ति। अत्रावसरे गृहमन्त्री एकां प्रदर्शनीम् अपि उद्घाटयिष्यति। एतस्मिन् सम्मेलने G20 इत्येतस्य समूहदेशानां विशेषामन्त्रितदेशानाम् अन्ताराष्ट्रीय निकायानां प्रमुख प्रौद्योगिकी समवायानाम् अथ विभिन्न क्षेत्राणां प्रायः 900 प्रतिनिधयः प्रतिभागितां करिष्यन्ति। रक्षामन्त्रिणः स्वास्थ्यमन्त्रिणः च उपस्थितौ मिलेट्स् इत्येतस्य स्थूलान्नस्य उपयोगं वर्धयितुं सशस्त्रबलानां कर्मिभ्यः खाद्यसुरक्षां च सुनिश्चेतुं सन्धिज्ञापनपत्रेषु हस्ताक्षरणं विधास्यते। भारतस्य मिलेट् क्रान्तिः इति स्थूलान्नस्य स्वास्थ्यलाभप्रयोगविषये अथ पर्यावरणीयं लाभम् उद्दिश्य जागरूकतां वर्धयति। सममेव एषा मिलेट् क्रान्तिः कृषि अभ्यासानां पुनर्जीवनाय कृषकाणां समर्थनप्रयासैः प्रेरिता अस्ति। हिमाचल प्रदेशस्य कारस्थले निरुद्धाः 25 अविपालकाः 3 पर्यटकाः च राष्ट्रीय आपत् प्रतिकार बलेन भारत तिब्बत सीमा सुरक्षा बलेन च ससुरक्षं निष्कासिताः। ध्येयमिदं यत् रविवासरे कारस्थले अतिवृष्टिकारणेन एते जनाः निरुद्धाः आसन्। जुलाई मासस्य 12 दिनाङ्के राष्ट्रीय आपत् प्रतिकार बलस्य अधिकारिणः प्रेम कुमार नेगी इत्येतस्य नेतृत्वे सञ्चालिते संयुक्ताभियाने 28 जनाः साफल्येन निष्कासिताः। ऋतुविज्ञान विभागेन बिहार, पश्चिम बंगाल, सिक्किम, मेघालय राज्येषु रक्तवर्णीया सञ्चेतना प्रसारिता। एतेषु राज्येषु अतिवृष्टेः आशंकाम् अभिलक्ष्य एषा सञ्चेतना प्रसारिता अस्ति। अत्रान्तरे ऋतुविज्ञान विभागेन जनाः अवधानतायै सञ्चेतिताः। हरियाणायाः उत्तरवर्ती क्षेत्रेषु वृष्टिः कारणेन जलौघस्य स्थितिः समुत्पन्ना। हरियाणायाः मुख्यमंत्री मनोहर लाल खट्टरः प्रधानमन्त्रिणा नरेन्द्र मोदिना सह मेलनं कृतवान् तथा च राज्ये सञ्चालितानाम् आपत्सहायता कार्याणां सूचनां प्रदत्तवान्। वृष्टिप्रभावितक्षेत्राणां निरीक्षणार्थं मुख्यमंत्री अम्बाला जनपदस्य यात्रां करिष्यति। राष्ट्रीय आपत् प्रतिकार बलं सेनाः च आपत्सहायता कार्येषु संलग्नाः सन्ति। अग्रिम 48 होरासु स्थितिः सामान्या भविष्यति इति आशास्यते। हिमाचल प्रदेशे अपि वृष्टिकारणेन सर्वानां नदीनां जलस्तरे वृद्धिः सञ्जाता, येन निकटवर्ती क्षेत्रेषु जलापूर्तिः अभवत्। वाणिज्योद्योग मंत्री पीयूष गोयलः गतदिने यूरोपीय मुक्त व्यापार संघस्य प्रतिनिधिमण्डलेन समं सम्मेलनं समाचरितवान्। एतस्य प्रतिनिधिमण्डलस्य नेतृत्वं स्विट्जरलैंड देशस्य आर्थिक प्रकरणानां सचिवः हेलेन बडलिगर आर्टिना करोति स्म। द्विदिवसीयम् एतत् सम्मेलनं लंदन नगरे सम्पन्नम्। एतस्य सम्मेलनस्य उद्देश्यं भारत यूरोपीय मुक्त व्यापार संघस्य मध्ये एकं निष्पक्षं पारस्परिकरूपेण च लाभप्रद व्यापक व्यापार संधि समायोजनम् अस्ति। इंडोनेशिया यात्रायां गतः विदेशमंत्री डॉक्टर एस जयशंकरः अद्य जकार्ता नगरे आयोक्ष्यमाणे आसियान भारत पूर्वेशिया शिखर सम्मेलने अथ आसियान क्षेत्रीय मंचे विदेशमन्त्रिणां सम्मेलने सम्मिलितः भविष्यति। आसियान केन्द्रित क्षेत्रीय विमर्शः सहभागिता च भारत प्रशान्ते आसियान समूहस्य केन्द्रीयतां प्रति भारतस्य सुदृढ़ प्रतिबद्धतायाः प्रतीकत्वेन अस्ति। विदेशमन्त्री एस जयशंकरः गतदिने इंडोनेशिया, मलेशिया, ऑस्ट्रेलिया, वियतनाम सहितानाम् अनेकेषां देशानां स्वीय समकक्षैः समं सम्मेलनं समाचरितवान्। द्विपक्षीय सहयोगं च अवलम्ब्य चर्चितवान्। डॉक्टर एस जयशंकरः गतदिने लाओ पीपुल्स डेमोक्रेटिक रिपब्लिक इत्येतस्य उपप्रधानमन्त्रिणं विदेशमन्त्रिणं च मिलितवान्। अत्रान्तरे द्विपक्षीय सम्बन्धानां बहुपक्षीय सहयोगस्य च विषये समीक्षां कृतवान्।
अत्रान्तरे विदेशमन्त्रिणा जकार्तानगरे निवसन् भारतीयसमुदायः अपि सम्बोधितः। भारत इण्डोनेशिया देशयोः मध्ये गताः सम्बन्धाः प्रकाशिताः। भारत वेस्ट इण्डीज़ दलयोः मध्ये द्वयोः निकषस्पर्धयोः शृङ्खला डोमिनिकायां समारब्धा। एतया शृङ्खलया सह भारतं विश्व क्रिकेट् निकषस्पर्धायाः अग्रिमसंस्करणाय स्वयात्रायाम् आरब्धवत्। प्रथमस्पर्धायाः प्रथमे दिवसे भारतं भद्रं प्रदर्शनं कृतवत्। भारतेन वेस्ट इण्डीज़ दलस्य सर्वे क्रीडकाः 50-अधिकैकशत धावनाङ्केषु क्रीडातः बहिः कृताः। अनन्तरं प्रथमदिवसस्य क्रीडायाः समाप्तिं यावत् 80 धावनाङ्काः अपि भारतेन निर्मिताः। साम्प्रतं दलनायकेन रोहित शर्मणा सह यशस्वी जायसवाला च क्रीडन्तौ स्तः। तत्रैव कन्दुकक्षेपकः रविचन्द्रन अश्विनः उत्कृष्टं प्रदर्शनं कृतवान्, अपि च 5 क्रीडकान् क्रीडातः बहिः कृतवान्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।